ఓం గం గణపతయే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. ముక్కోటి ఏకాదశి సందర్భముగా లక్ష్మీ గణపతి స్వామి వారికి మహాన్యాసపూర్వక శ్రీరుద్రాభిషేకము, అలాగే లక్ష దూర్వాయుగ్మ పూజ అంటే లక్ష గరిక పూజ, శ్రీరుద్రాభిషేకం అంటే 121 నమ్మకాలతోటి మహాన్యాసపూర్వకంగా స్వామివారికి విశేషమైన ద్రవ్యాలతోటి 108 కొబ్బరికాయలు, అలాగే చెరుకు రసం ఇత్యాది ద్రవ్యాలతో స్వామివారికి విశేషముగా అభిషేకము. అలాగే తర్పణ ప్రియో గణేశ, గణపతికి తర్పణాలంటే ఇష్టము. అటువంటి చతురావృత్తి తర్పణము అంటే 444 సార్లు గణపతికి తర్పణం అనేది జరుగుతుంది. ఆ యొక్క గణపతి చతురావృత్తి తర్పణము. అలాగే యోమోదక సహస్రేణ యజతే సవాంచిత ఫలమాప్నోతి, సహస్ర మోదక హోమం అంటే 1000 ఉండ్రాళ్ళు హోమం చేయడం వల్ల గణపతి అభీష్టం, మన యొక్క అభీష్టాలను సిద్ధింపజేస్తారు గణపతి. ఆయన మన యొక్క అభీష్టాలను సిద్ధింపజేస్తారని చెప్పి మనకి గణపతి అధర్వ శీర్ష ఫలశ్రుతిలో తెలుస్తోంది. దాన్ని పురస్కరించుని గణపతికి యోమోదక సహస్రేణ యజతే అనే యొక్క నామాన్ని పురస్కరించుకుని సహస్ర మోదక హోమము, అలాగే గణపతికి లక్ష దూర్వాయుగ్మ పూజ ఇత్యాది క్రతువులని ఈ యొక్క ముక్కోటి ఏకాదశి సందర్భముగా నిర్వహిస్తున్నాము. ఈ యొక్క క్రతువునంతా కూడా సామాజిక మాధ్యమం ద్వారా వీక్షించి లక్ష్మీ గణపతి స్వామివారి యొక్క కృపకి పాత్రులు కాగలరు అని కోరుచున్నాము. ఓం గం గణపతయే నమః. ఓం లం నమస్తే గణపతయే త్వమేవ ప్రత్యక్షం తత్వమసి త్వమేవ కేవలం కర్తాసి త్వమేవ కేవలం ధర్తాసి త్వమేవ కేవలం హర్తాసి త్వమేవ సర్వం కల్విదం బ్రహ్మాసి త్వం సాక్షాదాత్మాసి నిత్యం అహం లక్ష్మీ సత్యం లక్ష్మీ అవత్వం మాం అవక్తారం అవశ్రోతారం అవధాతారం అవధాతారం అవానోచానవశిష్యం అవపశ్చాత్తాత్ అవపురస్తాత్ అవోత్తరాత్తాత్ అవదక్షిణాత్తాత్ అవచోద్ధ్వాత్తాత్ అవాధరాత్తాత్ సర్వతో మాం పాహి పాహి సమంతాత్ త్వమాన్మయస్త్వం జన్మయః త్వమానందమయస్త్వం బ్రహ్మమయః త్వం సచ్చిదానందాద్వితీయోసి త్వం ప్రత్యక్షం బ్రహ్మాసి త్వం జ్ఞానమయో విజ్ఞానమయోసి సర్వం జగద్ తత్తో జాయతే సర్వం జగద్ తత్తిష్టతే. Amen.
देवताः परिवार समेत श्री लक्ष्मी गणपति प्रियतां सर्वसंपदस्तु। ब्रह्मणां ब्रह्मणस्पदान शृण्वन्नोतिभिः सेदसादनं वृणो देवी सरस्वती वाजेभिर्वाजिनीवती धेनामवित्र्यवतु ओंकार मंत्र संयुक्त नित्यं ध्यायन्ति योगिनः कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। नमस्ते देव देवेश नमस्ते परमेश्वर नकाराय नमो नमः। ओं भूर्भुवः स्वः ओं नं नमस्ते रुद्रमन्यव उदोत इषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात इषुष्वतमा शिवं बभूवते धनुः शिवाशरव्या जातवतजानो रुद्रमृडया याते रुद्र ओं नमो भगवते रुद्राय ओं नं पूर्वांगरुद्राय नमः। महादेवं महात्मानं महापातकनाशनं महापापहरं वन्दे मकाराय नमो नमः। ओं भूर्भुवः स्वः ओं मं निधनपतये नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः ऊर्ध्वलिंगाय नमः। हिरण्याय नमः हिरण्यलिंगाय नमः। सुवर्णाय नमः सुवर्णलिंगाय नमः। दिव्याय नमः दिव्यलिंगाय नमः। भवाय नमः भवलिंगाय नमः। शर्वाय नमः शर्वलिंगाय नमः। शिवाय नमः शिवलिंगाय नमः। ज्वलाय नमः ज्वललिंगाय नमः। आत्माय नमः आत्मलिंगाय नमः। परमाय नमः परमलिंगाय नमः। एतत् सोमस्य सूर्यस्य सर्वलिंगस्थापयति पानि मन्त्रं पवित्रम्। ओं नमो भगवते रुद्राय मम ओं दक्षिणाङ्गरुद्राय नमः। शिवं शान्तं जगन्नाथं लोकानुग्रहकारणं शिवमेकपरं वन्दे शिकाराय नमो नमः। ओं भूर्भुवः स्वः ओं शिं अपैत मृत्युर्मृतन्न आगन् वैवस्वतो नो भयं कृणोतु वर्णं वनस्पते दिवाभिरश्रीरदागोरयस्य दीपतिः। ओं नमो भगवते रुद्राय पश्चिमाङ्गरुद्राय नमः। वाहनं वृषभोजस्य वासुकिः कण्ठभूषणं वामे शक्तिधरं वन्दे वकाराय नमो नमः। ओं भूर्भुवः स्वः ओं वां प्राणानां ग्रन्थिरसरुद्रो माविशान्तकः तेनान्नेनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि। ओं नमो भगवते रुद्राय ओं वां उत्तराङ्गरुद्राय नमः। यत्र कुत्रस्थितं देवं सर्वव्यापिनमीश्वरं यल्लिङ्गं पूजयेन् नित्यं जकाराय नमो नमः। ओं भूर्भुवः स्वः ओं यं यो रुद्रो अग्नो यो अप्सज ओषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। ओं नमो भगवते रुद्राय ओं यं ऊर्ध्वाङ्गरुद्राय नमः। महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। संवर्तादितरप्रदीपकनक प्रस्पर्धितेजोमयं गम्भीरध्वनिसा भवेदजनकं ताम्राधरं सुन्दरम् अर्धेन्दुद्युतिलोलपिङ्गलजटा भारप्रबद्धोरगं वन्दे सिद्धसुरासुरेन्द्रं पूर्वमुखं सूरिणः। ओं नमो भगवते रुद्राय ओं पूर्वमुखाय नमः। एभ्यो घोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। कालाभ्रभ्रमराञ्जनद्युतिरिभं यावृत्तपिङ्गेक्षरं कर्णोद्भासदभोगमत्कमनिप्रौद्येन पुरं सर्पप्रोतकपालचित्तरं व्याखेन दच्छेखरं वन्दे दक्षिणमीश्वरस्य विलभ्रूभङ्गरौद्रमुखम्। ओं नमो भगवते रुद्राय मम ओं दक्षिणमुखाय नमः। वामदेवाय सद्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवस्वमः भवोद्भवाय नमः। प्रालेयाचलबिन्दुकुन्दतबलं गोक्षीरथेन प्रभं भस्माभ्यक्तपथङ्गदेहज्वालावलीलोचनं ब्रह्मेन्द्रादिमरुद्गणैः स्तुतिपदैरभ्यच्युतं योगिभिर्वन्देऽहं सकलं कलङ्कलितं स्थाणोर्मुखं पश्चिमम्। ओं नमो भगवते रुद्राय शिं ओं पश्चिममुखाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः। कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रबधनाय नमः सर्वभूतनमः। गौरङ्गं गपमङ्गिलं सुदलकं व्यापाण्डगण्डस्थलं भ्रूविक्षेपकटाक्षवीक्षणं संसक्तकरुणोत्फलं स्निग्धं बिम्बफलाधरं भरतं नीलालकालङ्कृतं वन्दे पूर्णशशाङ्कमण्डलनभं भक्तं सरस्वोत्तरम्। ओं नमो भगवते रुद्राय वां ओं उत्तरमुखाय नमः। ईशानस्य रामेश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा अस्तु सदाशिवों व्यक्ताव्यक्तगुरेतरं परतरं क्षत्रिं जगत्पात्मकं तस्मादुत्तमदत्वमक्षरमिदं ध्येयं सदा योगिभिः। ओंकाराय समस्तमन्तरकं सूक्ष्मात् परं शान्तं पञ्चममीश्वरस्य पदं खव्याप्ततेजो
तपोमणिम् ओम नमो भगवते रुद्राय यं ओम ऊर्ध्वमुखाय नमः ऊर्ध्वे पशुपतिः पादु दक्षिणे पादु शङ्करः तस्य मे पादु विश्वेशो नीलकण्ठस्तुतोत्तरे ईशान्यां पादु मे शर्वो याज्ञेयां पार्वतीपतिः नैऋत्यां पादु मे रुद्रो भादिव्यां नीललोहितः ऊर्ध्वे त्रिलोचनः पादु अधरायां महेश्वरः एताभ्यो दिभ्यस्तु सर्वतः पादु शङ्करः नारुद्रो रुद्रमर्चयेत् न्यासपूर्वकं जपोहोमार्चनाभिषेकं व्याख्यास्यामः याते रुद्रशिवा तनोरघोरा पापकाशिनी तजानस्तुर्भाषन्तपयागिरिशन्दाभिजाक्षीः शिखारे नमः अस्मिन् महत्यं नवेन्दरिक्षे भवाधि तेषागो सहस्रयोधने वधन्वार्धन्मसि शिरसे नमः सहस्राणि सहस्रशोजे रुद्रादिभूम्यां तेषागो सहस्रयोधने वधन्वार्धन्मसि कलाटाय नमः अपुंसस्युषद्वसुरन्तरिक्षसद्धोदावे दिशदतिर्दुरोनसत् निषद्वरसदृदद्यो महदद्यागोजार्दजाद्रजार्दं बृहत् भ्रुवोर्मध्याय नमः त्र्यम्बकन्द्रामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिवबन्धनान् मुखा शिवोन सोना भव मुखाय नमः नीलग्रीवाश्रिगन्धाः सर्वाधः क्षमाचराः तेषागो सहस्रयोधने वधन्वार्धन्मसि कण्ठाय नमः नीलग्रीवाश्रिगन्धादिवगो रुद्रा उपसृताः तेषागो सहस्रयोधने वधन्वार्धन्मसि उपकण्ठाय नमः नमस्ते अस्वादिधायाना तदाय धृष्टवे उभाभ्यामुदधे नमो बाहुभ्यां तपधन्वने बाहुभ्यां नमः याते हे धर्मेष्टमहस्ते बभोवधे धनुः तर्यास्मान् विश्वदस्त्वरिक्वया परिभुजा उपबाहुभ्यां नमः ये तीर्थानि प्रजन्त श्रीकामन्दोरिशङ्गिनः तेषागो सहस्रयोधने धन्वार्धन्मसि हस्ताभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमः भवोद्भवाय नमः अङ्गुष्ठाभ्यां नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमः मनोन्मनाय नमः तर्जनेभ्यां नमः अघोरेभ्यो घोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते रुद्ररूपेभ्यः मध्यमाभ्यां नमः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् अनामिकाभ्यां नमः ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा सदाशिवो देवानागो हृदयेभ्यः हृदयाय नमः नमो गणेभ्यो गणपतिभ्यश्च वो नमः पृष्ठाय नमः नमस्तक्षभ्योर्दकारेभ्यश्च वो नमः कक्षाभ्यां नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमः पार्श्वाभ्यां नमः विद्यन्धरस्तपर्जनोर्जल्योपालभागोमुदा अनेशन्नस्येषम आभुरसिंहतिः हिरण्यगर्भस्ववर्तनाग्रे धूतस्य जातपथरेक आसीत् सदाधारपृथिवीन्द्यामुदेवाङ्गस्मै देवाय हविषा विधेमः आभ्ये नमः मेढुष्टमशुपदपशुवो न सुबला भव परमे वृक्ष आयुधन्विधाय कृत्रिमसान आचर्पणागम्य प्रजागिः सत्ये नमः ये भूतानामधिपतयो विशिखासक्कपर्दिनः तेषागो सहस्रयोधने वधन्वार्धन्मसि गुह्याय नमः ये अन्येषु विविध्यन्ति पात्रिषं भोजनान् तेषागो सहस्रयोधने वधन्वार्धन्मसि अण्डाभ्यां नमः सचिरा जातवेदाः अक्षरं परमं पदं वेदानागोचर उत्तमं जातवेदसे सतमाना ब्रह्मभूर्भुवस्वरो अपानाय नमः मानो महान्तुमानोर्भगं मानौक्षन्तुमानौक्षतं मानो गृहे पितृमोदमातरं प्रियामानस्तर्वोर्धुररीर्षः गुरुभ्यां नमः एषते रुद्रभागस्तञ्जुषस्वते नामसेन परो मूजपदो देह्यपदतन्भाविनागः सकृतिवासाः ज्ञानोभ्यां नमः सगोसर्षजित्सोपपामाहुषद्योर्धन्हा प्रतिहिताभिरस्ताः बृहस्पते प्रतीयार्थेन रक्षोहामित्रागो उपबाधमानः जङ्घाभ्यां नमः सर्वोह्येषु रुद्रस्तस्मै रुद्राय नमोऽस्तु गुल्फाभ्यां नमः ये पथां पथरक्षदायलप्रदाजिभ्युतः तेषागो सहस्रयोधने वधन्वार्धन्मसि पादाभ्यां नमः अध्यवोचतिभक्ता प्रथमो दैव्यो भेषज गहीक सधर्मान् जम्भयन् सर्वाहस्यनादुधान्यः कवचाय नमः नमो बिल्मिनेत कवचने धर्मस्रुताजितस्रुतसेनाजितः उपकवचाय नमः नमो सुनीलग्रीवाणि सहस्राक्षारि भीडुषे हतोजयस्य तत्त्वानोऽहं देभ्यो नमः तृतीयनेत्राय नमः प्रमुञ्चधन्वनस्तुभयोरात्मियोर्ध्यां यास्य देहस्तेषमपराता भगवो भव तेषागो सहस्रयोधने वधन्वार्धन्मसि इति दिग्बन्धः ॐ नमो भगवते रुद्राय नमस्कारण्यसेत् ॐ मूर्ध्यै नमः नं नासिकायै नमः ॐ ललाटाय नमः ॐ मुखाय नमः ं कण्ठाय नमः ं वामहस्ताय नमः राम्नाभ्यै नमः ं पादाभ्यां नमः सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः भ्यां नमः
नमो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च तन्नो अग्निवरुणस्य विद्वान् देवस्य हेडोपजातिष्ठाः यजस्वभनमस्सोरुना नो विश्वाद्वेषामो सप्रो मध्यस्पद नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च ओम नमो भगवते रुद्राय नमः ओम नेत्रयोस्थाने आग्नेय दिग्भागे अग्नेय नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च वन्नपन्था भवैं कृणोतु यस्मिन् नक्षत्रे जमनेतराजाः यस्मिन् देवाः नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च ओम नमो भगवते रुद्राय ओम कर्णयोस्थाने दक्षिणदिग्भागे नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च असुन्मन्तवैरमानमिच्छस्तेन स्केत्यां दस्करस्यान्वेति ओम नमो भगवते रुद्राय स्थाने निर्भागे नृतये नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च तत्त्वायां ब्रह्मणा वन्दमानसदाशास्ते नमानो हिर्भिः अहेनमानो वर्णेह भोजर्गो समान आदि प्रमोषेः नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च ओम नमो भगवते रुद्राय ओम बाहुः स्थाने वस्तुलिग्भागे वरुणाय नमः ओम भूर्भुवस्सुवः ओम नमः शंभवे नमः यो भवे नमः शंकराय नमः जस्कराय नमः शिवाय सुभद्राय च अनोर्युद्धसदनेभिरद्धरगोसहस्रणी भ्रुवयाः यज्ञम् आयो अस्मिन् हविषमादयस्वयूयं वा दस्तस्तिभिस्सदानः नमः शंभवे नमः जस्कराय नमः शिवाय सुभद्राय च ओम नमो भगवते रुद्राय ओम तन्मेमन शिवसंकल्पवस्तु यदत्र षष्ठं दृढजगो सुवीर्यज्ञस्य विच्यनवराममाय्यं सर्वञ्जत्रिगोशतं तन्मेमन शिवसंकल्पवस्तु यज्जाग्रतो दौरमदैतसर्वन्दत्स्वप्तस्य देवेति दूरङ्गमन् ज्योतिषां तरेकन्दन्मेमन शिवसंकल्पवस्तु येनेदं विश्वं जगतो बभूव ये देवापि महतो ज्ञातवेदाः तदेवाग्निस्तद्वानिस्तसूर्यस्तचन्द्रमः शिवसंकल्पवस्तु येन द्यो पृथिवीचान्तरिक्षं जये पर्वतः प्रतिशोधिश्चातेनेदन्निजव्याप्तं प्रजानां तन्मेमन शिवसंकल्पवस्तु मनोहृदय देवालय विद्या आपोजे सूर्यरश्मिः स्त्रोत्रे चक्षुषे सञ्जरं दन्दन्मेम पवित्रेण वसो सूर्यस्य रश्मिभिः मधुवः माध्वेर्न सन्तोषधेः मधुरक्तदोषस्य मधुमत्पाद्यवमृजः मधुद्योरस्थमप्यता वनस्पतिर्मधुमागो अस्तु सूर्यः माध्वीर्गावो भवन्तु नः स्वादुरिन्द्राः ओम त्र्यंबकं यजामहे सुगन्धे पुष्टवर्धनमानक्षेमप्रदायामि आवाहयामि పదకొండు ఏది కిట్టిగడ రాలేదు ఇంకా కళ్యాణం చంద్రకృష్ణ కాకేరా రే మేస్త్రిని జాగ్రత్తగా ఒకదాని తర్వాత ఒకటి వరుసగా చేయించండి ఏం చేద్దాం ओम नमो भगवते रुद्राय ओम नमस्ते रुद्रमन्यवोदेशवे नमः नमस्ते सुधन्वने भव्यामते नमः या देशस्यपतमा शिवं भगवते धनः शिवाचरविजया तपतया नो रुद्रमतया या ते रुद्रशिवाधनो रघोरापापकाशिनी तया सर्वकाशन्तमया गिरिजन्ता
भिजागसीः यामिशङ्गिरिशन्तहस्ते बिभरिष्यस्तवे शिवाङ्गिरित्रवाङ्गुरुमाहि पुंसेश्वरिशं जगत् शिवेन वचसा त्वा गिरिशाच्छा वदामसि यथानः सर्वमिज्जगद यक्ष्मकुंसुमनासत् अध्यबोधदधिवक्ता प्रथमो दैव्योऽधिजक् अहेकुश्च सर्वाञ्जम्भयन् सर्वास्तयातु धान्यः असौ यस्ताम्रो अरुण उत बभ्रस्वमङ्गलः कथितो दीक्षिस्त्रताः सहस्रशोभैषाकुं हेड इमहे असौ यो वसर्पटनेलग्रेवो विलोहितः उदैनं गोपादृशन्नदृशन्नुद्रुपोस्तुं विश्वभूतानि सदृष्टो मृडयादनः इंका कुद्दिगा ग्रीवाय सहस्राक्षाय मेढुहे ततो ये अस्य सत्त्वानो हन्तेभ्यो नमः कृमं च धन्वरस्त्वं भयोरार्योर्जियां याश्च देहस्तैषवपराता भगवोमुपा अवदत्यधनस्त्रं सहस्राक्षरे निशीर्षल्यानां प्रकाशवनस्तमनाभव वेद्यधनकवर्तिनवशल्यो अनेशन्नत्यशमाभरत्यशङ्कते राते हेतुमे षट्टमहस्ये भगवते धनः तयास्वान् विश्वदस्वमयक्षुया परिभुजा नमस्ते अस्वायुधायान तथा विष्णवे उभाभ्यामदते नमो बाहुभ्यां तव धर्मणे हरिते खन्वनो हेतुरस्वान् कृतक्ष विश्वतः अथो जयशिषित्तवारे अस्मनदेकं नमस्ते विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनानीयदिशाधिपतये नमो नमो वृक्षेभ्यो ऋगेभ्यो पशूनां पतये नमो नमः सस्पृञ्जराय कुशेमदेवधीनां वास्तवार्तावों नमः नमाख्यतनेन प्रख्यतनेन क्रियेभ्यो देवानागोत्रेभ्यो नमो क्षिणगेभ्यो नमो वितरमक्तेभ्यो नमः निरहतेभ्यो नमः विमुक्तेभ्यः याते रुद्रस्वा नमः शिवा स्वाहा वेत्सरितवाद्रस्तवेत्सरे ध्यानमृदेवसे एवाङ्गुत्रादवसे पुत्रे ददान सबरद्भवते तुलस्पदे पुष्पं ग्रामे स्पन्नाद्रवरणानो द्रौतरोपदेशविक्षयत्तराणवदावदेवदे छल्यरोस्त्रराजवदा मानवमहान्तपदमानोर्पकं मानवक्षतपदमानं क्षतमानवदे पुत्रबोधमात्रं प्रियपत्रबोधप्रादेयरसः वीरान् मानवप्रभावदवद्रविस्पन्दर्भधावदवदयारात्ते गोग्रौद्रुग्ने क्षेत्रराडुनस्पदे स्त्रक्षादनो महादेवाय नमः नमो षण्डवाहवेशरान्ये काण्डपतये नमो नमः क्षेत्रौरजरब्दपदो नामधये नमो नमः बब्लो सारविदादरेन्नामधये नमो नमः हरिकेशारवुद्रेपस्थानामधये नमो नमः भवस्ते हेत्यगनामधये नमो नमः रुद्राजादरामणे क्षेत्रानामधये सुत्कादवत्कादरपकात्काद्रेप्यादरवसोत्यादरश्चादमनात्कादरवहिन्दारवकोक्त्यादावत्कादरवस्ते नमः बाहुभ्यान्दवन्मने परदे धर्मणोदर्स्पान् वक्तुस्तः नमस्ते तमगन्मस्ते राजा काट्यार्गप्रेष्ठाद्रवो अहरर्याद्रवेष्प्याद्रवः पागम्रव्याद्रस्याद नमः सौर्मिराद्रवः पञ्जाद्रवनसज्जाद्रवः कर्माणानजाविद्वदे धर्माख्यदे प्रख्यदे मुकुर्योग्यो देवानां नमः क्षत्रुजः सङ्ग्रहितुर्यस्तवो नमो तत्सद्यो प्रालेभ्यः कर्माणे एकस्तवो नमः पुण्यश्चे एकदोनसारेभ्यस्तवो नमः शिवमदेशकुदक्षयत्वराणपदावदेवदे छल्यलोष्टमनरादेवदा मानवदेवपुत्रमोदमानरमदेवस्त्रवोत्रादेरसः मनस्तोगतरयमानानि समानगौरमानस्ते सदेलाहवेदात्मनोत्रवामदौदरविस्पन्दोर्मदावदेवदे तुमरस्त्रक्षातनोधरिववृष्टदातन सर्वदेवहे तैनं गोपाद्रोषान्नद्रसाद्यः तैन विश्वाभूतान्तनुष्टवृणरात्रः नमोस्त्रेण क्लेवालदास्त्राक्षालमेडसे मण्डलमनस्तमवदोरात्रयोत्सां यास्तदेस्तदमः प्रात् अवदत्तदनस्तकं शास्त्राक्षरते शलेन शैलशिल्यानामकाशरेण मानवस्याभिभ्यो समद्योरक्तन्दरद्दप्रगुण्डानामदरे नमो नमश्चैतने जलधरादिगुण्डानामदरे नमो नमः शबद्योदनमाभिभ्यस्तवो नमो नमः आरक्षद्यो शरद्यस्तवो नमो नमः शब्दवद्दस्तवो नमो नमः सेनेन्द्यस्तदानेन्द्यस्तवो नमो नमः स्वमुद्यो
सर्वाभ्यस्तवामदेभ्यस्तवो नमो नमस्तेभ्योऽस्मदेभ्यस्तवो नमः नमामि समदेभ्यस्तवो नमो नमो व्रातेभ्यो व्रातवदेभ्यस्तवो नमो नमः गणेभ्यो गणपतिभ्यस्तवो नमो नमः विरोपेभ्यो विस्मरोपेभ्यस्तवो नमो नमः तदेभ्यो अर्धपदेभ्यस्तवो नमो नमः सेनाभ्यस्तवो नमो नमः शत्रुभ्यस्तवो नमो नमस्तक्षभ्यो धर्मारेभ्यस्तवो नमो नमः पुण्यश्चेभ्योऽनुसारेभ्यस्तवो नमो नमः श्रद्धो धर्मभ्यस्तवो नमो नमः मृगादिभ्यस्तवो नमो नमः स्वाभ्यस्तवो नमः पशुपतले धर्मो नीलग्रीवार्षिति गण्डाय धर्मः कवर्तने समुद्रप्तये साधर्मः सहस्राक्षाडत सततं नेत्रमो ग्रेषाडत नमो रस्ताडतमापनाय धर्मो बृहदे धर्मधिगसे धर्मो वृद्धाय संरत्मने धर्मो क्रियाज्ञप्रमाय धर्मः सवेदाडत नमो गुरुमयातां संज्ञा धर्मः सोदस्यादर्भिप्याडत नमो ज्येष्ठादिकनिष्ठा धर्मः पूर्वदाडत आवरदाडत नमः सोऽभ्याधर्मसज्ञा धर्मो डाम्या दक्षिण्या धर्मो रोल्या कल्या धर्मः सोक्षाडत अवसान्या धर्मो वन्या दक्षिणाडत नमः वर्मणे तवरोदने धर्मो विलमने कपदने धर्मः सदाडत तसरणाडत नमो दुन्दुभ्याता हरण्या धर्मो दष्टमेक पुरोषार धर्मो दोतार प्रेहिता धर्मो जङ्गने स्पार्गार धर्मने धर्मः सत्यादिवत्या धर्मः कात्या धर्मेभ्या धर्मः सोत्या धरस्या धर्मो नात्या धर्मैलन्दा धर्मः कोप्या तावत्या धर्मो वस्त्या तावस्त्याडत नमः वास्तवजात वास्तवाडत ओम नमः सोमाड धर्मस्ताड धर्मस्ताम्राड धारणाड धर्मस्ताड धर्मस्त्रे धर्मस्ताड वंदगालवेशनं तन्नस्तुभवे चन्द्रस्पदेवं चान्द्रश्चान्द्रश्चान्द्रे सहस्रशैल्यावरः सहस्राक्षदात्रवातसवोम विस्मृतवत्वा पुरसारे वेदकं सर्वं गौतमृतमौर्यं यदन्नेनातिरोहते तवस्तमहिमादोद्गारगुष्टवुर्यः पादोऽष्टपुष्पाभूतानि त्रिपादश्चामृतं दिवे त्रिपादोत्तमोदयत्पुर्यः पादोऽष्टयः भवात्मनः तस्मात् विराडदाडदाविराजोदिपुर्यादरादोत्करित्कलपस्तादिनन्दासाद्यार्थरश्चरस्मान् केचोपराधरः गावोः जग्रतस्मात् तस्मात् जातारवराडिपुरशं जाततोः गदराविजकल्पयन्मुखण्डकमस्तुबाहो बाहोराजन्यकृतः वोरोदरश्चरत्तैश्चः वद्यागं सोद्रोदारदालं तममृतोदारः लक्षो सूर्योदारदा शेरस्तोद्योत्सवत्रापत्याम्बवन्यस्तोत्रात् तदालोकागं कल्पयन् वेदाहमेदं मृषं महान्तं सर्वाणि रूपाणि विचाविदरद्रोपमेते तत्पुरदश्चस्मादानमग्रे नान्यः पण्डावित्करेण अजप्रजापतिस्तुर्वेन्तः चारिमानवहुदावजातश्चरेरः प्रजान्ति गौरिं यो देवेभ्याधिपते यो देवानां रोहितः पूर्वजो देवेभ्यो दाधर्मोच्चार्य ब्राह्मणेर्तं रामं जयन्तः तस्त्वैवं ब्राह्मणो विज्ञातश्चदेवासुलवसे इष्टमणिदानामं मनसाना सर्वमणिदानदच्छन्यो रावणेमहे गातुं जग्दारा गातुं जग्दपदे देवी स्पस्तरस्तनः संयतस्तदेवं शान्तिश्चान्तिश्चान्तिः भद्रम्मस्तेवाक्षवरत्राहस्तरङ्गये स्तुच्छवाग्नस्तनोभे विषयमदेवहेदं राजोहरत्रैन्द्रोक्तस्रवाः स्वस्तनस्तार्क्ष्योरिश्चनमेदस्तनो बृहस्पतिर्लादवं शान्तिश्चान्तिश्चान्तिः ओम् आतवातरात्तात् सर्वतो मां बाहि वायुदमन्तात् पङ्गार्मरस्तन्मरहात्मं नारदमरस्तं ब्रह्ममरहात्मं सत्यनारायणाद्वदेदोषे सर्वं जगदन्मणिमरेस्तदे सर्वं जगदन्मणि प्रत्येकं भौमिरापोनलोनलोनवहं दत्वारि वाक्पदाने त्वं गणत्रियाधेदः द्वन्द्यहत्रियाधेदः त्वं सत्रत्रियात्मकः त्वामिजोगनोत्यादिन्द्रत्कन्दं ब्रह्मात्मं विश्वस्तम् नासमिदः प्रसदे पोष्टोस्ताभ्यास्तेन्द्रियेण बलायामि सञ्जामि वातं यश्चगो सरस्वते गो सवितारं जवाजनौ आदित्यां विश्चगो सूर्यं ब्रह्माणं बृहस्पतिं वसवस्ता परस्तादभिसन्नन्दगारत्रेण छन्दसा
आदित्यास्तावश्चादविषण्डदुदागतेन छन्दसा बृहस्पतिस्त्वा परिष्ठादभिषण्डतु पान्तेन छन्दसा क्षेत्रे सवे देवालस्पदाम्ने तिक्तायो दायवरता शृणोतना सदनो हिमासेरवे सदेभिः देवागुष्टादरस्वाविशोते आदेव तन्मरुतानो संभवेतो अभिनो वीरो अर्वदक्षमेता देवावप्रौरसवतेतिकाना आवरसोन्नो रुद्रेह बोधे हरिणो रुद्रस्य हेतुस्तु हे स्वतम् पवत्रे रुद्र आवो राजानो यक्ष्वामहे सोमनसादरुद्रन्नमो निर्देवमसरण्डवस्व अयं मे विश्ववे सरोजं शिवाविवरसनः तान्यज्ञश्च मादरा सर्वानवरदामहे पुनराय पुनर्भगः पुनर्ब्रह्मणमयित्वा पुनर्द्रविणमयित्वा जन्मेरे आयुत्वार्यवच्छसे रेतः प्रयुज्यते जन्मराजोदज्वज्जनः तेन स प्रजसङ्गरो भद्रं वस्तेवाक्षवरिदत्ताः यसेमदेव हितं यदायुः स्वस्ति नः पूषा विश्ववेदाः यो अरिष्टनेमिः ॐ शान्तिश्चान्तिश्चान्तिः त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं धत्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि अतं वक्ष्मि अवत्तं माम् अवश्रोतारम् अवधातारम् अवपसादोश्चेहापवात् पुनः शासनानशने अभि विरातो अतिपौरुषः पश्चाद्भो मिमदो पुरः
पृथिव्यायम् अपागं रेतागं विजन्मते ॐ मूर्धानं दिवो रतिं पृथिव्या वैश्वानरमृताय जातमग्निम् कविगुं सम्राजमधिसञ्जनानापात्रं जनयन्त देवाः ॐ सप्तते अग्ने समिधः सप्तजिह्वाः सप्तऋषयः सप्तधाम प्रियाणि सप्तहोत्रा सप्तधात्वा यन्ति सप्तयोनिरावृणस्वा घृतेन स्वाहा होते सर्वं वै पूर्णाहुते सर्वमेवाप्नोति अभयं वै पूर्णाहुते अस्यामेव प्रतिष्ठते ऊर्ध्वरा पापं परमेश्वभूतं यत्पुण्डरीकं पुरमध्य सद्गुस्वरं जगनं विजोगस्तस्मिन् यदस्तदवासो वेदादो स्वरः प्रोक्तो वेदाङ्गे च प्रतिष्ठितः परस्य महेश्वरः गणपतये नमः प्रमथपतये नमस्ते अस्तलम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीवरदहोत्रये नमो नमः पुरुषाय विद्महे वक्रतुण्डाय धीमहि